श्रीदुर्गासहस्रनामस्तोत्रं विनियोगः। अस्य श्रीदुर्गासहस्रनामस्तोत्रमहामन्त्रस्य हिमवान् ऋषिः, अनुष्टुप् छन्दः, दुर्गा भगवती देवता, श्रीदुर्गाप्रसादसिद्ध्यर्थे पाठे विनियोगः। ध्यानम्। ॐ ह्रीं कालाभ्राभां कटाक्षैर्रिकुलभयदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करे रुद्वहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेद्दुर्गां जयाख्यां त्रिदशपरिवृतां सेवितां सिद्धिकामैः। ॐ श्री दुर्गायै नमः। ध्यानं समर्पयामि। ॐ शिवाथो मारमा शक्ति रनन्ता निष्कलामला शान्ता माहेश्वरी नित्या शाश्वता परमा क्षमा अचिन्त्या केवलानन्ता शिवात्मा परमात्मिका अनादिरव्यया शुद्धा सर्वज्ञा सर्वगाचला एकानेकविभागस्था मायातीता सुनिर्मला महामाहेश्वरी सत्या महादेवी निरञ्जना काष्ठा सर्वान्तरस्थापि चिच्छक्तिश्चात्रिलालिता सर्वा सर्वात्मिका विश्वा ज्योतिरूपाक्षरामृता शान्ता प्रतिष्ठा सर्वेशा निवृत्तिरमृतप्रदा व्योममूर्तिर्व्योमसंस्था व्योमधाराच्युतातुला अनादिनिधनामोघा कारणात्मकलाकुला ऋतुप्रथमजानाभिरमृतात्मसमाश्रया प्राणेश्वरप्रियानम्या महामहिषघातिनी प्राणेश्वरी प्राणरूपा प्रधानपुरुषेश्वरी सर्वशक्तिकलाकामा महिषेष्टविनाशिनी सर्वकार्यनियन्त्री च सर्वभूतेश्वरेश्वरी अङ्गदादिधरा चैव तथा मुकुटधारिणी सनातनी महानन्दा आकाशयोनिस्तथोच्यते चित्प्रकाशस्वरूपा च महायोगेश्वरेश्वरी महामाया सदुष्पारा मूलप्रकृतिरीशिका संसारयोनिः सकला सर्वशक्तिसमुद्भवा संसारपारा दुर्वारा दुर्निरीक्षा दुरासदा प्राणशक्तिश्च सेव्या च योगिनी परमाकला महाविभूतिर्दुर्दर्शा मूलप्रकृतिसम्भवा अनाद्यनन्तविभवा परार्था पुरुषारणिः सर्वस्थित्यन्तकृच्चैव सुदुर्वाच्या दुरत्यया शब्दगम्या शब्दमाया शब्दाख्यानन्दविग्रहा प्रधानपुरुषातीता प्रधानपुरुषात्मिका पुराणी चिन्मया पुंसा मिष्टदा पुष्टिरूपिणी पूतान्तरस्था कूटस्था महापुरुषसंज्ञिता जन्ममृत्युजरातीता सर्वशक्तिस्वरूपिणी वाञ्छाप्रदा नवच्छिन्ना प्रधानानुप्रवेशिनी क्षेत्रज्ञा चिन्त्यशक्तिस्तु प्रोच्यते व्यक्तलक्षणा मलापवर्जितानादि मायात्रितयतत्त्विका प्रीतिश्च प्रकृतिश्चैव।